ओम नमो नारायणाय। श्री नारायण कवचम। प्रिय भक्तों, भगवान श्री हरि विष्णु को नारायण के नाम से भी जाना जाता है, जो संपूर्ण सृष्टि के पालनकर्ता और रक्षक हैं। नारायण कवच का पाठ करने से व्यक्ति को भगवान श्री हरि विष्णु की कृपा प्राप्त होती है, जिससे उसे आध्यात्मिक शक्ति, मानसिक शांति और जीवन में सुख और समृद्धि प्राप्त होती है। इस कवच के माध्यम से व्यक्ति सभी प्रकार के संकटों, रोगों और शत्रुओं से बचाव करता है। नारायण कवच का उल्लेख विशेष रूप से श्रीमद् भागवत महापुराण के 6ठे स्कंध में किया गया है, जहाँ इंद्र भगवान नारायण के इस कवच का उपयोग करते हैं और असुरों पर विजय प्राप्त करते हैं। यह कवच भगवान श्री हरि विष्णु के विभिन्न रूपों और उनके अवतारों की स्तुति करता है, जो व्यक्ति के चारों ओर एक सुरक्षा कवच की तरह कार्य करता है। भय का अवसर उपस्थित होने पर नारायण कवच धारण करके अपने शरीर की रक्षा कर सकते हैं। नारायण कवच सही विधि से धारण करके व्यक्ति अगर किसी को छू भी ले तो उसका भी मंगल हो जाता है। ऐसी नारायण कवच की महिमा है। आइए श्रद्धा और भक्ति के साथ में श्रवण करते हैं। श्री गणेशाय नमः। अथ श्री नारायण कवचम। राजोवाच यया गुप्तः सहस्राक्षः सवाहानृपुसैनिकान् क्रीडन्यो विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्मः तदिहैकमनाः शृणु। विश्वरूपोवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादिकारान्तं दङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रोर्मध्ये ळकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारम् अस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तस्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्। ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटो वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु तव्याजिमुखादिषु प्रभु
पाया नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोनीतधरो वराः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याध्वर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तयोगात्थियोगनाथा पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् देशीर्षा मां पथि देवहेलनात् देवर्षिवर्या पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशो निर्जितात्मा यज्ञश्च लोकात् दौताज्जनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातुः धर्मावनायो रुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मद्दिन्दने विष्णुरिन्द्रपाणिः देवो परायणे मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मिनेमि भ्रमतत्समन्तात् भगवत्प्रयुक्तं दण्डग्दिदण्डग्ध्यधिसैन्यमासु कक्षं यथावात् सकोहतासः गदेशनस्पर्शन विश्वलिङ्गे निस्पिण्डि निस्पिण्डि जतप्रयासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्र पिशाच विप्रग्रघोरदृष्टिं धरेन्द्रविद्रावै कृष्णपूरितो भीमस्वनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मं छतचन्द्रच्छादय दिशां घोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतेभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेया प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोवश्छन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पाशदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विजिष्य सञ्जसायेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावासंस्पृशे सद्यः साध्वसात् सा विमुच्यते नाकुतश्चित् भयं तस्या विद्यां धारयतो भवेत्
राजदस्यु ग्रहादिव्यो व्याघ्रादिव्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्वजः योगधारण्या स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा यौ चित्ररथा स्त्रीर्बिभ्रतो यत्र द्वयक्षया गगनान्यत्पतत्सद्या सविमानो यवाक्षराः शावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुकोवाच य इदं शृणुयात् काले यो धारयति चादतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृधेश्वरान् इति श्रीमद्भगवद्महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। हरि ओं तत्सत्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडन्यो विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्मः तदिहैकमनाः शृणु। विश्वरूपोवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादिकारान्तं नङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रोर्मध्ये ळकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारम् अस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षत्मस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटो वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वतव्याजिमुखादिषु प्रभुः पाया नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोनीतधरो वराः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तु योगार्थयोगनाथा पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात्
दयशीर्षा मां पथि देवहेलनात् देवर्षिवर्या पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशो निर्जितात्मा यज्ञश्च लोकात् दौताज्जिनान्तात् बलोगणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातुः धर्मावनायो रुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मध्यन्दने विष्णुरिन्द्रपाणिः देवो परायणे मधो गृधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मिनेमि भ्रमतत्समन्तात् भगवत्प्रयुक्तं दण्डग्दिदण्डग्ध्यधिसैन्यमासु कक्षं यथावात् सकोहतासः गदेशनस्पर्शन विश्वलिङ्गे निष्पिण्डि निष्पिण्डि जतप्रयासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारीन् त्वं यातु धानप्रमथ प्रेतमात्र पिशाच विप्रग्रघोरदृष्टिं धरेन्द्रविद्राय वै कृष्णपूरितो भीमस्वनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मं छतचन्द्रछादय दुषां घोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतेभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेया प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोवश्छन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तुपाशदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विदेश्य सञ्जसायेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावासंस्पृशे सद्यः साध्वसात् सा विमुच्यते नाकुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्युग्रहादिव्यो व्याघ्रादिव्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्वजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा यौ चित्ररथा स्त्रीर्बिभ्रतो यत्र द्वयक्षया गगनान्यत्पतत्सद्या सविमानो यवाक्षराः शावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुकोवाच य इदं शृणुयात् काले यो धारयति चादतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्।
एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृधेश्वरान् इति श्रीमद्भगवद्महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। हरि ओं तत्सत्। राजोवाच यया गुप्तः सहस्राक्षः सवाहानृपुसैनिकान् क्रीडन्यो विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्मः तदिहैकमनाः शृणु। विश्वरूपोवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं नङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रोर्मध्ये ळकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारं मस्त्रुमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पासान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षत्मस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पासात् स्थलेषु मायावटो वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु तव्याजिमुखादिषु प्रभुः पाया नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोनीतधरो वराः रामोद्रिकूटेष्वति विप्रवासे सलक्ष्मणो व्याद्भर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तु योगार्थयोगनाथा पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् देशीर्षा मां पथिदेवहेलनात् देवर्षिवर्या पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशो निर्जितात्मा यज्ञश्च लोकात् दौताज्जनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातुः धर्मावनायो रुकृतावतारः मां केशवो गदया प्रातरव्यात्
गोविन्द आसङ्गमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मद्दिन्दने विष्णुरिन्द्रपाणिः देवो परायणे मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मिनेमि भ्रमतत्समन्तात् भगवत्प्रयुक्तं दण्डग्दिदण्डग्ध्यधिसैन्यमासु कक्षं यथावात् सकोहतासः गदेशनस्पर्शन विश्वलिङ्गे निष्पिण्डिजतप्रयासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णयचूर्णयारीन् त्वं यातु धानप्रमथः प्रेतमात्र पिशाचिविप्रग्रघोरदृष्टिं धरेन्द्रविद्राय वै कृष्णपूरितो भीमस्वनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवदारिसैन्यं मीशं प्रयुक्तो मम छिन्दी चक्षुंसि चर्मं छतचन्द्रच्छादय दिशां घोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतेभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेया प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोवश्छन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तुपाशदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मे नारायणात्मकं विदेशसिञ्जसायेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावा संस्पृशे सद्यः साध्वसात् सा विमुच्यते नाकुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्युग्रहादिव्यो व्याघ्रादिव्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्रजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा यौ चित्ररथा स्त्रीर्बिभ्रतो यत्र यक्षया गगनान्यत्पतत्सद्या सविमानो ह्यवाक्षराः सावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुकोवाच य इदं शृणुयात् काले यो धारयति चादतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृधेश्वरान् इति श्रीमद्भगवद्महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। हरि ओं तत्सत्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान्
क्रीडन्यो विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्मः तदिहैकमनाः शृणु। विश्वरूपोवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं नङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रोर्मध्ये ळकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारं अस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तस्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पासान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षत्मस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पासात् स्थलेषु मायावटो वामनो यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु तव्याजिमुखादिषु प्रभुः पाया नृसिंहो सूर्यूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोनीतधरो वराः रामोद्रिकूटेष्वति विप्रवासे सलक्ष्मणो व्याध्वर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तयोगात्थियोगिनाथा पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् देशीर्षा मां पथि देवहेलनात् देवर्षिवर्या पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशो निर्जितात्मा यज्ञश्च लोकात् दौताज्जनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायो रुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मद्दिन्दने विष्णुरीन्द्रपाणिः देवो परायणे मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मिनेमि भ्रमतत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यधिसैन्यमासु कक्षं यथावात् सकोहतासः
गदेशनस्पर्शन विश्वलिंगे निष्पिंडि निष्पिंडि जतप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्ण चूड़यारीन् तम यातु धान प्रमथ प्रेतमात्र पिशाच विप्रग्रघोरदृष्टिं धरेन्द्र विद्रा वै कृष्णपूरितो भीमश्वनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दी छिन्दी चक्षुंसि चर्मं छतचन्द्रच्छादय दिशां घोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतेभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेया प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोवश्छन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधारिणः बुद्धीन्द्रियमनः प्राणान् पान्तुपाशदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन न सर्वे यान्तु न समुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षुर्दुमदः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विदेश्य सञ्जसायेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावा संस्पृशे सद्यः साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्युग्रहादिव्यो व्याघ्रादिव्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्वजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथा स्त्रीर्बिभ्रतो यत्र द्वयक्षया गगनान्यत्पतत्सद्या सविमानो ह्यवाक्षराः शावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुकोवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृधेश्वरान् इति श्रीमद्भगवद्महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। हरि ओं तत्सत्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडन्यो विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्मः तदिहैकमनाः शृणु। विश्वरूपोवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म
सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं तथा कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं नङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रोर्मध्ये ळकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारं मस्त्रुमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तस्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्। ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पासान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षत्मस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पासात् स्थलेषु मायावटो वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु तव्याजिमुखादिषु प्रभुः पाया नृसिंहो सूर्यूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोनीतधरोवराः रामोद्रिकूटेष्वति विप्रवासे सलक्ष्मणो व्याद्भर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तयोगार्थयोगिनाथा पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् देशीर्षा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशो निर्जितात्मा यज्ञश्च लोकाद्दौताज्जिनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातुर्धर्मावनायो रुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गमात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मद्दिन्दने विष्णुरिन्द्रपाणिः देवो परायणे मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्मिनेमि भ्रमतत्समन्तात् भगवत्प्रयुक्तं दण्डग्दिदण्डग्ध्यधिसैन्यमासु कक्षं यथावात् सकोहतासः गदेशनस्पर्शन विश्वलिङ्गे निष्पिण्डि निष्पिण्डि जतप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्णयचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्र पिशाच विप्रग्रघोरदृष्टिं धरेन्द्रविद्रावै कृष्णपूरितो भीमस्वनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मं छतचन्द्रच्छादय दिशां घोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतेभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च
सर्वान्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेया प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोवश्छन्दोमयः प्रभु रक्षतु शेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वा पदव्यो हरेर्नाम रूपयानायुधारिणः बुद्धीन्द्रियमनः प्राणान् पान्तु पाशदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन न सर्वे यान्तु न समुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षुर्दमदः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विदेश्यसञ्जसायेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावासंस्पृशे सद्यः साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्युग्रहादिव्यो व्याघ्रादिव्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्वजः योगधारण्या स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा यौ चित्ररथा स्त्रीर्बिभ्रतो यत्र द्वयक्षया गगनान्यत्पतत्सद्या सविमानो यवाक्षराः श्रावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुकोवाच य इदं शृणुयात् काले यो धारयति चादतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाक्षतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृधेश्वरान् इति श्रीमद् भगवद्महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। हरि ओं तत्सत्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडन्यो विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्मः तदिहैकमनाः शृणु। विश्वरूपोवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं नङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रोर्मध्ये ळकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु
मकारम् अस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्। ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटो वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु तव्याजिमुखादिषु प्रभुः पाया नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोनीतधरो वराः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तयोगात्थियोगनाथा पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् देशीर्षा मां पथिदेवहेलनात् देवर्षिवर्या पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशो निर्जितात्मा यज्ञश्च लोकात् दौताज्जनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातुर्धर्मावनायो रुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मद्दिन्दने विष्णुरिन्द्रपाणिः देवो परायणे मधुः गृधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्मिनेमि भ्रमतत्समन्तात् भगवत्प्रयुक्तं दण्डग्दिदण्डग्ध्यधिसैन्यमासु कक्षं यथावात् सकोहतासः गदेशनस्पर्शन विश्वलिङ्गे निस्पिण्डि निस्पिण्डि जतप्रयासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारीन् त्वं यातु धानप्रमथः प्रेतमात्र पिशाच विप्रग्रघोरदृष्टिं धरेन्द्रविद्रावै कृष्णपूरितो भीमस्वनेरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मं छतचन्द्रच्छादय दिशां घोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतेभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वान्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेया प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोवश्छन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पाशदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं
भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षुर्दुमदः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन सतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विजिष्य संजसायेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावा संस्पृशे सद्यः साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्युग्रहादिव्यो व्याघ्रादिव्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्वजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा यौ चित्ररथा स्त्रीर्बिभ्रतो यत्र द्वयक्षया गगनान्यत्पतत्सद्या सविमानो यवाक्षराः शावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुकोवाच य इदं शृणुयात् काले यो धारयति चादतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृधेश्वरान् इति श्रीमद्भगवद्महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। हरि ओं तत्सत्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडन्यो विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्मः तदिहैकमनाः शृणु। विश्वरूपोवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं लङ्गुलङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रोर्मध्ये ळकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारम् अस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधा सविसर्गं फडन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पाशान् दधानुष्टुगुडुष्टबाहुः
जलेषु मां रक्षतमस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटो वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु तव्याजिमुखादिषु प्रभुः पाया नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतंस्य गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोनीतधरो वराः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याध्वर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तु योगार्थयोगनाथा पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् देशीर्षा मां पथि देवहेलनात् देवर्षिवर्या पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशो निर्जितात्मा यज्ञश्च लोकात् दौताजिनान्तात् बलोगणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातुः धर्मावनायो रुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मद्दिन्दने विष्णुरीन्द्रपाणिः देवो परायणे मधोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मिनेमि भ्रमतत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धिरिसैन्यमासु कक्षं यथावात् सकोहतासः गदेशनस्पर्शन विश्वलिंगे निष्पिंडि निष्पिंडि जतप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्ण चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्र पिशाच विप्रग्रघोरदृष्टिं धरेन्द्रविद्राय वै कृष्णपूरितो भीमस्वनेरे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दी छिन्दी चक्षुंसि चर्मं छतचन्द्रच्छादय दिशां घोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतेभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेया प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोवश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तुपाशदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहिता स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्म नारायणात्मकं विजिष्य सिञ्जसायेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा
परा वा संस्पृशे सद्यः साध्वसात् सा विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिव्यो व्याघ्रादिव्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा यौ चित्ररथा स्त्रीर्बिभ्रतो यत्र द्वयक्षया गगनान्यत्पतत्सद्या सविमानो यवाक्षराः श्रावालिखिल्यवचनादस्थीन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुकोवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृधेश्वरान् इति श्रीमद्भगवद्महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। हरि ओं तत्सत्।